श्रीगणेशाय नमः श्रीगणेशस्तोत्र नमो गणपतये तु व्यं नानामायाविलासिने मायाधारकवेशेण स्थिताय तु नमो नमः मायामोहविहीनाय साक्षिणे जगदादये ब्रह्मादये ब्रह्मविदे ब्रह्मणे वै नमो नमः अनन्ताय नमस्तुभ्यं हेरम्बाय चडुण्डये विघ्नेशाय त्रिनेत्राय लम्लोदर नमस्तु, नमस्तु देवा भक्ति नाना ते गजाननाय देवाय देवानां पतये नमः देवानां गर्वहन्ते च रक्षसाम्मर्दिने नमः भक्तिप्रियाय भक्तेभ्यो नानासौख्यप्रदायते अनन्ताननधारायानन्तहस्ताय ते नमः अनन्तशिरसे शिरसे व्यं ब्रह्मभूताय वेदसे शिवाय शिववन्द्याय शिवदाय नमो नमः अखण्डविभवायैव मूषकध्वजिने नमः मूषकश्रेष्ठवाहस्थायकदन्ताय ते नमः आदिमध्यन्तरूपाय सर्वकाराय ते नमः पाशाकुशधरायैव सर्वसूत्रे नमो नमः